अलसस्य कुतो विद्या अविद्यस्य कुतद्धनम् अधनस्य कुतो मित्रम् अमित्रस्य कुतः सुखम् नरस्याभरणं रूपं रूपस्याभरणं गुणः गुणस्याभरणं ज्ञानं ज्ञानस्याभरणं क्षमा मातृवत् परदारेषु परद्रव्येषु लोष्ठवत् आत्मवत् सर्वभूतानि यः पश्यति स पण्डितः विद्वत्त्वं च नृपत्वं च नैव तुल्यं कदाचन स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते सर्पः क्रूरः खलः क्रूरः सर्पात् क्रूरतरः खलः सर्पः शाम्यति मन्त्रेण दुर्जन नैव शाम्यति